श्री गणपती अथर्वशीर्ष। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खलिदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवतो माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवनुच्चानमयो शिष्यम् अवपश्चातात अवपुरस्तात् अवदरातात अवदक्षिणातात अवचोद्रातात अवद्धरातात सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्मयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि प्लेमे सति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसितोऽसि नित्यं त्वं शत्रुत्र्यात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूरं स्वरं गणादिपूर्व उच्चार्य वर्णादि तदन्तरम् अनुस्वार परतरः अर्धेण रुत्तं तारेण रुत्तम् एकत्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपम् बिन्दुस्तरूपम् नादसन्धानं संहितासन्धिः संहिषा गणेश विद्या गणकऋषि निश्चित गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाषाणं कृशधारिणं रुदं च वरदं हस्ते बिभ्राणं मूषकं ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकं देवं जगत्कारणमच्युतम् आविर्भूतं च सुष्ठुदो प्रकृते पुरुषात्तरम् एवं ध्यायितो नित्यं संयोगिनो योगिनं वरः। नमो रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते तु हस्तिलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः।